श्रीगुरुभ्यो नमः श्रीमात्रे नमः लक्ष्म्यष्टकं नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मीर्नमोऽस्तु ते नमस्ते गरुडारूढे डोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मीर्नमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःखहरे देवि महालक्ष्मीर्नमोऽस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवि महालक्ष्मीर्नमोऽस्तु ते आद्यन्तरहिते देवि आदिशक्तिमहेश्वरी योगज्ञे योगसम्भूते महालक्ष्मीर्नमोऽस्तु ते स्थूलसूक्ष्मे महारौद्रे महाशक्तिमहोदरे महापापहरे देवि महालक्ष्मीर्नमोऽस्तु ते पद्मासनस्थिते देवि परब्रह्मस्वरूपिणि परमेशी जगन्मातर्महालक्ष्मीर्नमोस्तु ते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्मातर्महालक्ष्मीर्नमोऽस्तु ते महालक्ष्म्यष्टकं स्तोत्रं यः पठेद्भक्तिमान्नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठेन्नित्यं महापापविनाशनं द्विकालं यः पठेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पठेन्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन्नावरदाशुभा प्रयत्नं नैते భక్తి అన్లిమిటెడ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకుని మీ అభిప్రాయాలను కామెంట్స్ రూపంలో తెలియజేయండి